शतानीक उवाच नाम्नां सहस्रं सवितुः श्रोतुमिच्छामि हे द्विज येन ते दर्शनं यातः साक्षात् देवो दिवाकरः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं स्तोत्रमेतन्महापुण्यं सर्वोपद्रवनाशनं न तदस्ति भयं किञ्चिद्यदनेन न नश्यति ज्वराद्यैर्मुच्यते राजन् स्तोत्रेऽस्मिन् पठिते नरः अन्ये च रोगाः शाम्यन्ति पठतः शृण्वतस्तथा सम्पद्यन्ते यथा कामाः सर्व एव यथेप्सिताः य एतदादितः श्रुत्वा सङ्ग्रामं प्रविशे नरः स जित्वा समरे शत्रूनभ्येति गृहमक्षतः पन्थ्यानां पुत्रजननं भीतानां भयनाशनं भूतिकारिदरिद्राणां कुष्ठिनां परमौषधम् बालानां चैव सर्वेषां ग्रहरक्षो निवारणम् पठते संयतो राजन् स श्रेयः परमाप्नुयात् स सिद्धः सर्वसङ्कल्पः सुखमत्यन्तमश्नुते धर्मार्थिभिर्धर्मलुब्धैः सुखाय च सुखार्थिभिः राज्याय राज्यकामैश्च पठितव्यमिदं नरैः विद्यावहं तु विप्राणां क्षत्रियाणां जयावहम् पश्वावहं तु वैश्यानां शूद्राणां धर्मवर्धनम् पठतां शृण्वतामेतत् भवतीति न संशयः तच्छृणुष्व नृपश्रेष्ठ प्रयतात्मा ब्रवीमि ते नाम्नां सहस्रं विख्यातं देवदेवस्य भास्वतः अस्य श्रीसूर्यसहस्रनामस्तोत्रस्य वेदव्यासऋषिः अनुष्ठुप् छन्दः सविता देवता अभीष्टसिद्ध्यर्थे जपे विनियोगः ध्यानम् ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटीहारी हिरण्मयवपुर्धृतशङ्खचक्रः ॐ विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणः शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः कपर्दी कल्पपादृद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषकपिः कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथोरधिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्दिनकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेताः परावरः परपरज्ञस्तरणिरंशुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतङ्गः पतगस्ताणुर्विहङ्गो विहगोवरः हर्यश्वो हरिताश्वश्च हरिदस्वो जगत्प्रियः
त्र्यम्बकः सर्वदमनोभावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्निस्तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शशिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वशुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरधी हिरण्यरेता सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कश्मलापहः तमोघ्नोद्वान्तता वह्निर्होतान्तकरणो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमताम्बरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जङ्गमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निस्थितिस्थेयस्थविरोधनिरञ्जनः प्रद्योतनो रथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्ताण्डो मरुतां पतिः मरुत्वान्दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गगामी त्रिग्मांशुर्घर्मांशुर्दीपधीधितिः सहस्रदीधितिर्ब्रध्नः सहस्रांशुर्दिवाकरः गभस्तिमान् दीदितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिबृहस्पतिः अहिमानूर्जितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभोऽमृताहारस्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिश्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतस्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् रोगदः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणं कलताम्बरः आरोग्यकारणं सिद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् ब्रध्नो बुधो महान् प्राणवान् धृतिमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रान्तुर्विद्योतनोद्योतः सहस्रकिरणः कृती केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृत कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीशस्त्रैलोकेश्यो वशानुगः तेजस्वी सुयशा वर्ष्मी वर्णाध्यक्षो बलिप्रियः
यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगतिराशुगो गतिमान् खगः गोपतिर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनप्रियः मरीचिमाली सुमतिः कृत्याभिक्यविशेषकः शिष्टाचारः शुभाचारः स्वचाराचार तत्परः मन्दारो माठरो वेणुक्षुधा पक्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर्वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापहश्रेष्ठो युगावर्तो युगादिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुश्चैर्नकारो वृद्धिदो नलः बलभृद्बलदो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्रः पद्मयो निर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासः कृष्णवासा दिग्वास्तास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमान् जलदृग्भास्वान् मोक्षहेतुरयोनिजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः मङ्गल्यकर्ता तरणिर्वेगवान् कश्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः प्रभाकरोजितरिपुः सुजनोरुणसारथिः कुनाशीसुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गल्यचारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशुक्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेतः प्रथितः प्रयतात्मा स्थिरात्मकः शतबिन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदस्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः सुरधस्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयाळुः सूक्ष्मधीक्षान्तिक्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचना महावराहः प्रियकृद्दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽधमहेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्तसप्तिः परापरः सर्वोदधिस्थितिकरः स्थितिस्थेयस्थितिप्रियः निष्कळः पुष्कलो विभुर्वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः
बलवान् ज्ञानवांस्तत्त्वमोङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निर्दिनकृद् भगवान् कारणापहः नीलकण्ठो धनाध्यक्षश्चतुर्वेदप्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणो बुधः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो बिन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युर्विद्यावान् विदितो बली घर्मदो हिमदो हासः कृष्णा वर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्ततुरगः सप्तलोकनमस्कृतः सम्पूर्णोऽध जगन्नाथः सुमनः शोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अङ्गिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यः कान्तिः कान्तिप्रियो मुनिः सन्तापनः सन्तपन आतपस्तापसाम्पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्तः कञ्जनो जगतां पतिः जगत्पिता प्रीतमनः सर्वखर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोधरणो धरणीधरः धराध्यक्षो धर्मराजो धर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्तनितो नलः उत्तरोऽनुत्तरस्तापि अवाक्पतिरपाम्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनक्षेमः शूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वतगुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहारसञ्चारी प्रद्योतो द्योतितानलः सन्तापहृत् परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारगतिविच्छेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्रार्ची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकधृर्महोत्साहो महामायो महाशनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृताम्बरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस्त्यक्षरो नीललोहितः एकोनेकस्त्रयीकालः सविता समितिञ्जयः शाङ्गधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्टि च नाकपाली दिवि स्थितः वदान्यो वासुकिर्वैद्य आत्रेयोधपराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेशो मुकुटी पद्महस्तो हिमांशुभृत् सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुरनिर्देश्यो महालयः महारथो महानीशस्येषः सत्त्वरजस्तमः धृतातपत्रप्रतिमो विमर्शी निर्णयस्थितः अहिंसकः शुद्धमतिरद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहरवपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहेशस्तिमिरापहः सैंहिकेयरिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपोदितिजो रत्नकान्तिः प्रभामयः
जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथस्वर्णशरीरधृक् निरालम्बो गगनगो धर्मकर्मप्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमांस्तथा च धनधान्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीयगुणोन्नृणी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरसिद्धः सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवानप्रमेयपराक्रमः मनुस्वामी मनुपतिर्मानो मन्वन्तराधिपः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि नाम्नां सहस्रं सवितुः पराशर्यो यदाहमे धन्यं यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानोर्नामानुकीर्तनात् यस्त्विदं शृणुयान्नित्यं पठेद्वा प्रयतो नरः अक्षयं स्वर्गमम्बाद्यं भवेत् तस्योपसाधितं नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्यमाश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् सुखी प्रियदर्शनः जीवेद्वर्षशतायुष्यः सर्वव्याधिविवर्जितः नाम्नां सहस्रमिदमं सुमतः पठेद्यः प्रातः शुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूताः सुपर्णमिव सर्वमहोरगेन्द्राः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परः शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्
श्रीभीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप्तधा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनः सृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धनः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे पारायणे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदाशङ्कपाणिर्मुकुन्दः
भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्वौर्मुखमपि दहनो यस्य वास्तेयमप्तिः अन्तःस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौसेयवासं श्रीवत्साकं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षःस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याम मायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्तानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्धनः प्रभूतस्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्याळः प्रत्यः सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिष्कृतः वसुर्वसुमनः सत्यः समात्मा समितः समः
अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भभ्रू विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यग्नो वेदाग्नो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्ज गदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् न मे यात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुर्तमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मः पराक्रमः भूतभव्य भवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्
इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्दिः परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विणः स्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृत्तपः सोमः पुरजित् पुरसत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा
महोदधि सयोऽन्तकः अजो महार्हः स्वाभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवः स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीसः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्धकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिर्
शक्तिरव्यक्तः शतमूर्तिः शताननः एको नैकस्तवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाज्ञो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदम्बरो स्वत्था चानुर्रान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वाः सप्तेदाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतः स्वास्यः प्राग्वंसो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मः परायणः अभिप्रायः प्रियार्होरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विणः सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः सर्वरीकरः अक्रूरः पेसलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाश
शासनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तस्त्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तधाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री सार्ज्ञधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी सार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी सार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी सार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनः समुद्रः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्धमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सधोत्ताय शुचिस्तद्गतिमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतिथिरत्यासु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः
वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्वौश्च चन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीं लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति। अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दना। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतानि वासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ॐ नमः इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम
रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीरामनाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे नमः ॐ नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अन्यन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताः विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।